वैश्व अभिवादये। अहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। वैश्विकानिश्चितता मध्ये प्रधानमन्त्रिणः नरेन्द्रमोदिनः संयमसन्धारणाय परस्य निवेदनस्य चतुर्दशी अस्ति प्रभावः। विभिन्नानां राज्यानां मुख्यमन्त्रिणः अपि सम्बद्धं निर्देशं प्रकाशितवन्तः। तावत् इन्धनापूर्तिं न्यूनां कर्तुम् अथ अनावश्यकं क्रयणं नैव कर्तुं प्रदत्तं गताः सन्ति परामर्शाः। पुदुचेरी प्रदेशे शपथग्रहणः अद्य वर्तते। एन् रङ्गासामी तत्र पुनः एकवारं प्रदेशस्य नवमुख्यमन्त्रित्वेन स्वीकुर्यात् शपथवचनम्। ब्रिक्स विदेशमन्त्रिणाम् उपवेशने सहभागितां कर्तुम् अतिथीनाम् आगमनक्रमः अस्ति प्रवर्तमानः। भारतस्य अध्यक्षतायां मे मासस्य 14-15 दिनाङ्कयोः आयोजितं भवेत् उपवेशनम्। डोनाल्ड ट्रम्प इत्येषः सामाजिके सञ्जालपटले प्रकाशिते विज्ञापने वेनेजुएला इत्येतत् स्थलं प्रतिपादितवान्। संयुक्तराज्यामेरिकादेशस्य 51तमं राज्यं वेनेजुएला स्थलस्य अन्तरिमराष्ट्रपतिपदासीना डेल्सी रोड्रिगेज इत्येषा प्रकाशितवती असन्तोषम्। थाईलैंड ओपन बैडमिंटन इत्येतस्यां प्रतियोगितायां भारतीयं सात्विक चिराग युगलं सारल्येन एव जयं समर्ज्य प्रतियोगितायाः कृतवत् शुभारम्भम्। अद्य एकलस्पर्धायां लक्ष्यसेनः अथ पीवी सिन्धुः कुर्यातां स्वीयाभियान समारम्भम्। अथ वार्ताः विस्तरेण। असमराज्ये डॉक्टर हिमंता बिस्वा शर्मा इत्येषः अनुक्रमं द्वितीयं वारं मुख्यमन्त्रिपदाय शपथवचनं स्वीकृतवान्। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी अपि उपस्थितः आसीत्। राज्ये एप्रिल मासस्य 9 दिनाङ्के समाचरिते मतदाने जनता प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे राष्ट्रियजनतान्त्रिकसंयुतिदलाय पूर्णं बहुमतं प्रदत्तवती। जनतायाः एषः स्पष्टजनादेशः मुख्यमन्त्रिणः बिस्वा शर्मा इत्येतस्य शक्तिसमन्वितस्य नेतृत्वस्य अथ प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे केन्द्रप्रशासनेन प्रवर्तितासु नीतिषु विश्वासं प्रकटयति, यद्धि न केवलं प्रदेशाय प्रत्युत पूर्वोत्तरक्षेत्राय प्रगतेः अथ निरन्तरतायाः प्रतीकभूतम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी वैश्विकानिश्चितता मध्ये संयमसन्धारणाय जनतां परामृष्टवान्। एतस्य परामर्शस्य उत निवेदनस्य चतुर्दिशि प्रभावः दरीदृश्यते। एतस्मिन् सन्दर्भे उत्तरप्रदेश मध्यप्रदेश सन्निभानां विभिन्नानां राज्यानां मुख्यमन्त्रिणः परामर्शान् प्रकाशितवन्तः सन्ति। अथ उक्तवन्तः च ते यत् जनाः इन्धनापूर्तिं न्यूनां कुर्वन्तु, अनावश्यकं क्रयणं च मा कुर्वन्तु इति। केन्द्रशासिते प्रदेशे पुदुचेरी प्रदेशे अद्य एन् रङ्गासामी पञ्चमवारं मुख्यमन्त्रिपदाय शपथवचनं स्वीकुर्यात्। अत्रावसरे भाजपा इत्येतस्य राष्ट्रियाध्यक्षः नितिननवीनः अपि उपस्थितः स्यात्। कार्यक्रमात् प्राक् रङ्गासामी नितिननवीनेन अथ अन्यैः नेतृभिः समं विमानपत्तनात् लोकभवनं यावत् मार्गीयं प्रचारं कुर्यात्। भारतस्य अध्यक्षतायां श्वः प्रभृति आयोज्यमाने ब्रिक्स विदेशमन्त्रिणाम् उपवेशने सहभागितां कर्तुं वैदेशिकानाम् अतिथीनाम् आगमनं समारब्धमस्ति। एतस्मिन् क्रमे भारतीय विदेशमन्त्रालयेन दक्षिणाफ्रीकादेशस्य अन्ताराष्ट्रियसम्बद्धायाः सहयोगमन्त्रिपदासीनायाः रोनाल्ड लामोला इत्येतस्याः नवदेहल्यां स्वागतं समाचरितम्। अवधेयं यत् प्रवर्तमानवर्षे भारतं ब्रिक्स विदेशमन्त्रिणां सम्भववेशनस्य अध्यक्षतां समाचरति। नवदेहली स्थितस्य अखिल भारतीय आयुर्विज्ञानसंस्थानस्य 51तमः दीक्षान्तसमारोहः विगतदिने आयोजितं गतः। अत्रान्तरे संस्थानस्य आहत्य 23,500 छात्रेभ्यः उपाधयः प्रदत्तं गताः।
उपराष्ट्रपतिः CP राधाकृष्णन्वर्यः दीक्षान्तसमारोहे मुख्यातिथित्वेन सहभागितां समाचर्य संस्थानस्य प्रतिभासम्पन्नेभ्यः छात्रेभ्यः पदकानि प्रमाणपत्राणि च प्रदत्तवान्। तावत् समारोहे केन्द्रीयस्वास्थ्यमन्त्री JP नड्डा अपि उपस्थितः आसीत्। समारोहं सम्बोधयन् उपराष्ट्रपतिः कथितवान् यत् नवदेहलीस्थितम् अखिलभारतीयायुर्विज्ञानसंस्थानं जगति विश्वस्य अथ उत्कृष्टतायाः प्रतीकत्वेन प्रसिद्धम् अस्ति। The medical professionals of AIIMS have gone on to achieve the top positions in reputed institutions, not only within the country, but across the globe. AIIMS has also played an important role in the training of foreign nationals, expanding our educational footprint globally. By integrating clinical service with a just culture of safety and relentless focus on research standards, it has become the architect of excellence. It has set the gold standard for how a modern healthcare academy should be governed. CBI इति समवायेन मे मासस्य 3 दिनाङ्के आयोजितायाः ऐषमः नीट UG इत्येतस्याः परीक्षायाः सम्बद्धप्रश्नपत्रस्य तथा कथितविधिना प्रागेव प्रसारणस्य सन्दर्भे मंगलवासरे प्राथमिकी अंकिता अभवत्। राष्ट्रियपरीक्षासमित्या चिकित्साप्रवेशपरीक्षापरा ऐषमः नीट UG इत्यस्याः परीक्षायाः प्रश्नपत्रप्रसारणस्य आरोपेषु मंगलवासरे निरस्तीकरणाय समुद्घोषणा अपि विहिता। अथ प्रशासनेन CBI इत्यनेन अनियमिततानाम् आसां निरीक्षणाय आदेशाः अपि प्रख्यापिताः सन्ति। एतदर्थं निरीक्षणं विधातुं CBI इत्येतस्य विशेषदलस्य संघटनं विहितमस्ति, यद्धि देशस्य विभिन्नस्थानेषु जयपुर नासिकादिषु गत्वा कार्याचरणं करोति। अवधेयम् अस्ति यत् इयं परीक्षा मे मासस्य 3 दिनाङ्के भारतस्य 51,500 नगरेषु अथ अन्यदेशानां 14 नगरेषु आयोजिता आसीत्। येयं परीक्षा प्रायः 23 लक्ष पञ्जीकृत परीक्षार्थिभ्यः आयोजिता आसीत्। पश्चिमबंगालस्य पूर्वमन्त्री अथ वरिष्ठः तृणमूल कांग्रेस नेता सुजीत बसुः धनाशोधनप्रकरणे निगडितः अभवत्। प्रवर्तननिदेशालयेन विगतदिने असौ कोलकातानगरस्य एकस्मिन् विशिष्टे न्यायालये उपस्थापितः। ततः सुजीत बसुः 10 दिनात्मकाय निग्रहणाय सम्प्रेषितः। सुजीत बसुः इत्येतम् आलक्ष्य आरोपः अस्ति यत् असौ दक्षिणदमदम नागरपालिकायां विभिन्नेषु पदेषु नियुक्त्यर्थं प्रायः 150 अभ्यर्थिनाम् अवैधरीत्या नियुक्तिं सम्पादितवान्। एतदर्थम् असौ प्रभूतमात्रायां सम्पत्तिम् अपि तत्र प्राप्तवान् आसीत्। मालदीव देशस्य विदेशमन्त्रिपदासीना इरुथिशम एडम इत्येषा स्वीयां प्रथमाम् आधिकारिकयात्राम् उद्दिश्य भारतं प्राप्तवती अस्ति। तदीयायाः एतस्याः ऐतिहासिकयात्रायाः उद्देश्यं भारत मालदीव देशयोः मध्यगतानां सम्बन्धानाम् इतोपि सुदृढीकरणम् अस्ति। अवधेयमस्ति यत् द्वयोरपि देशयोः मध्ये राजनयिकसम्बन्धानां स्थापनाय 60 वर्षाणि प्रपूरितं गतानि। अतः मालदीव देशस्य विदेशमन्त्रिणः एषा यात्रा भारत मालदीव देशयोः पुरातनानां मित्रवत् सम्बन्धानां नवं समारम्भम् अपि प्रदर्शयति। राष्ट्रीय स्वयंसेवक संघस्य सरकार्यवाहः दत्तात्रेय होसबालेः भारत पाकिस्तान सम्बन्धेषु उक्तवान् यत् आतंकवादस्य उत्तेजनापूर्णघटनानां च कठोरतया प्रत्युत्तरं प्रदेयम्, किन्तु संवादमार्गाः पिहिताः न स्युः। असौ उक्तवान् यत् कूटनीतिकसम्बन्धान् यथावत् स्थापयितुं संवादः परमावश्यकः, अथ उभयोरपि देशयोः मध्ये सम्पर्कोऽपि प्रवर्तमानः स्यादिति। If the Pakistan is the pinpricks it's trying to give, like in Pulwama, etc., we have to answer wholesomely according to the situation, because the security and self-respect of a country and a nation has to be protected, and the government of the day should take note of it and take care of it. But at the same time, we need not close the doors. We should always be ready to engage them in dialogue. That's why diplomatic relations are maintained. Okay. Trade and commerce goes on. Yeah. Visas are being given.
So that we should not stop it. But because there should be a window for always for a dialogue. असौ राष्ट्रीय स्वयंसेवक संघस्य सरकार्यवाहः तावत् एतदपि उक्तवान् यत् सनातनधर्मसन्दर्भे तमिलनाडु विधानसभायां नेतृत्वप्रतिपक्षस्य उदयनिधि स्टालिन् इत्येतस्य च वक्तव्ये एतदपि उक्तं तेन यत् अयं तस्य व्यक्तिगतः विचारः वर्तते अथ जनतया निर्वाचने तदीयं प्रत्युत्तरं बहु सम्यक्तया प्रदत्तं। सरकार्यवाहः उक्तवान् यत् सनातनम् एतस्य राष्ट्रस्य आत्मा चेतना च वर्तते यदि कस्यापि कथनेन न समापयितुं शक्यते। It's his opinion and people have answered it in the elections. So, but one thing, see, Sanatana will not go because somebody says. Ultimately, what is Sanatana? See, because I feel there should not be light, or I feel there should not be shadows, it won't go. Sanatana is the spirit and soul of this nation. Sanatana is not a religious practice. Sanatana is a value, a worldview. Sanatana is as we were discussing science and what is Sanatana? Sanatana is that which is eternally there, eternal. That eternity is Sanatana. संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः सामाजिके सञ्चालपटले विज्ञापनं प्रकाशितवान् अथ लिखितवान् यत् वेनेजुएला इत्येतत् स्थलं संयुक्त राज्य अमेरिका देशस्य 51तमं राज्यं भविष्यति। एतस्मिन् विषये वेनेजुएला स्थलस्य अन्तरिम राष्ट्रपतिपदासीना डेलसी रोड्रिगेज इत्येषा असन्तोषम् अभिव्यक्तवती। अथ खेलवार्तासु थाईलैंड ओपन बैडमिंटन इत्येतस्यां प्रतियोगितायां भारतीयं सात्विक चिराग युगलं सारल्येन एव जयं समर्ज्य प्रतियोगितायाः शुभारम्भं कृतवत्। तावदद्य एतस्याः प्रतियोगितायाः एकलस्पर्धायां लक्ष्य सेनः अथ पीवी सिन्धुः स्वीयाभियानसमारम्भं कुर्याताम्। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।